अष्टमसर्गः पुष्पकानुवर्णनम्। स तस्य मध्ये भवनस्य संस्थितं महाद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः। तदप्रमेया प्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवं गतं वायुपते प्रतिष्ठितं व्यराजतादित्यपरस्य लक्ष्मवत्। न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महर्हरत्नवत् न ते विशेषा नियताः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपः समाधानपराक्रमार्जितं मनः समाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनम्। मनः समाधाय तु श्रीग्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महर्दिनां यशस्विनामग्र्यमुदामिवालयम्। विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यतः वहन्ति यं कुण्डलशोभितानना महासना व्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचना महाजवा भूतगणाः सहस्रशः वसन्तपुष्पोत्करचारुदर्शनम्। वसन्तमासादपि कान्तदर्शनम्। सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः।